अमृतसञ्जीवन धन्वन्तरि अथा परमहं वक्ष्येऽमृतसञ्जीवनं स्तवं यस्यानुष्ठानमात्रेण मृत्युर्दूरात् पलायते असाध्याः कष्टसाध्याश्च महारोगाभयङ्कराः शीघ्रं नश्यन्ति युश्च प्रवर्धते शाकिनी ढाकिनी दोषा कुदृष्टी ग्रहशत्रुजा प्रेतवेतालयक्षोत्था बाधा नश्यन्ति चाखिला दुरितानि समस्तानि नानाजन्मोद्भवानि च संसर्गजविकाराणि विलीयन्तेऽस्य पाठतः सर्वोपद्रवनाशाय सर्वबाधाप्रशान्तये आयुः प्रवृद्धये चैतत् स्तोत्रम् परममद्भुतम् बालग्रहाभिभूतानाम् बालानाम् सुखदायकम् सर्वारिष्टहरम् चैतद्भलपुष्टिकरम् परम् बालानाम् जीवनायैतत् स्तोत्रं दिव्यं सुधोपमम् मृतवत्सत्वहरणम् चिरञ्जीवित्वकारकम् महारोगाभिभूतानां, भयव्याकुलितात्मनां, सर्वाधिव्यादिहरणं, भयघ्नमृतोपमम् अल्पमृत्युश्चापमृत्युः पाठाब्धस्यः प्रणश्यति जलाग्निविषशस्त्रारी न हि शृङ्गीभयम् तथा गर्भरक्षाकरं स्त्रीणाम् बालानाम् जीवनप्रदं महारोगहरं रूणा मल्पमृत्युहरं परं बालावृद्धाश्च तरुणा नरा नार्यश्च दुःखिता भवन्ति सुखिनः पाठाद्यस्य लोके चिरायुषः अस्मात् परतरं नास्ति जीवनोपाय ऐहिकः तस्मात् सर्वप्रयत्नेन पाठमस्य समाचरेत् आयुतावृत्तिकं वाथ सहस्रावृत्तिकं तथा तदर्दं वा तदर्दं वा पठे दे तच्छ भक्ति कलशे विष्णु आराध्य दीपं प्रज्वाल्य यत्नत सायं प्रातश्च विधिवत् स्तोत्रमेत पठेत् सुधीः सर्पिषा हविषा वापि सम्यावेनाथ भक्तितः दशांशमानतो होमं कुर्यात् सर्वार्थसिद्धये अथ स्तोत्रम् नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिलोकपाय नमो नमस्ते किल कामदाय नमो नमस्ते किलकारणाय नमो नमस्ते किल रक्षकाय नमो नमस्ते सकलार्तिहर्त्रे नमो नमस्ते विरुचप्रकर्ते नमो नमस्ते विश्वधत्रे नमो नमस्ते निखिलोकभद्रे सृष्टं देवचराचरं जगदिदम् ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संहृतये तदेव निखिलं रुद्रस्वरूपेण ते संसिच्यामृतशीकरैर्हर महारिष्ठम् चिरम् जीवय योदन्वन्तरिः संज्ञया निगदितः क्षीराब्दितो निःसृतो हस्ताभ्याम् जनजीवनाय कलशम् पीयूषपूर्णम् दध आयुर्वेदमरीरचनरुजाम् नाशय सत्त्वम् मुदा संसिच्यामृतशीकरैर्हर महारिष्ठं चिरञ्जीवय स्त्रीरूपं वरभूषणाम्भरधरं त्रैलोक्यसम्मोहनं कृत्वा पाययति स्मयः सुरगणान् पीयूषमत्युत्तमं चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सत्त्वम् मुदा संसिच्यामृतशीकरैर्हर महारिष्टं चिरञ्जीवय चाक्षुषोधधि सम्प्लावभूवेदपजाप्षाकृते सिञ्च सिञ्चामृतर्कनैश्चिरम् जीवय जीवय पृष्ठमन्दरनिर्घोर्णनिद्राक्षकमठाकृते सिञ्च सिञ्चामृतकणैश्चिरम् जीवय जीवय याञ्चाच्छलबलित्रासमुक्तनिर्झर वामन सिञ्च सिञ्चामृतकणैष्ठिरम् जीवय जीवय धरोद्धारहिरण्याक्षघातक्रोडाकृते प्रभो सिञ्च सिञ्चामृतकणैश्चिरम् जीवय जीवय तत्रा स विभो सिञ्च सिञ्चामृतकणैश्चिरं जीवय जीवय क्षत्रियारण्यसञ्च्छेदकुठारकरकरेणुक सिञ्च सिञ्चामृतकणैश्चिरम् जीवय जीवय रक्षो राजप्रतापावदिशोषणाशुगराघव सिञ्च सिञ्चामृतकणैश्चिरं जीवय जीवय भूभारासुरसन्दोहकालाग्ने रुक्मिणीपते सिञ्च सिञ्चामृतकणैश्चिरं जीवय जीवय वेदमार्गरतानर्ह विभ्रान्त्यै बुद्धरूपधृक् सिञ्च सिञ्चामृतकणैश्चिरं जीवय जीवय कलिवर्णाश्रमास्पष्टधर्मैर्धैकल्किरूपभात् सिञ्च सिञ्चामृतकणैश्चिरं जीवय जीवय असाध्यः कष्टसाध्या ए महारोघाभयङ्कर चिन्दिता नाशु चक्रेण चिरं जीवय जीवय अल्पमृत्युं चापमृत् क्युम्महोत्पातानुपद्रवान् बिन्धिभिन्धि गदाघास्तैश्चिरम् जीवय जीवय अहम् न जाने किमपि समाश्रये नाथ पदाम्बुजन्ते कुरुष्व तद्यन्मनःसीप्सितं ते सुकर्मणा केण समक्षमीयाम् त्वमेव तातो जननी त्वमेव त्वमेव नातश्च त्वमेव बन्धुः त्वमेव त्वमेव सर्वं मम देव न मेऽपराधम् प्रविलोकय प्रभोपराधसिन्धोश्च दयानिधिस्त्वम् तातेन दुष्टोऽपि सुतः सुरक्षते दयालुतातेव तु सर्वदास्मान् अहह न मां सदा करुणया निजया परिपूरितः भुवि यदि मेन हि रक्षकः कथमहो मम जीवनमत्र वै दह दह कृपया त्वम् यादिजालम् विशालम् हर हर करवालम् चाल्पमृत्योकरालम् निजजनपरिपालं जनपरिपालम् त्वाम् भजे भावयालम् कुरु कुरु बहुकालम् जीवितम् मे सदालम् न यत्र न जानम् व्रतं न योगो न च विष्णुचर्चा न पितृगोविप्रवरामदार्चा स्वल्पायुषस्तत्र जना भवन्ति अथ मन्त्रम् क्लीं श्रीं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय नाशय क्षौ आरोग्यं कुरु कुरु ह्रीं दीर्घमायुर्देहि देहि स्वाहा फलश्रुति अस्य जापादल्पमृत्युः प्रशाम्यती गर्भरक्षाकरं स्त्रीणां बालानां जीवनं परम् शतं पञ्चाशतं शक्त्याथवा पञ्चाधिविंशतिम् विजेभ्यस्तु दीर्घायुषाप्तये भूर्जपत्रे विलिख्येद कंठे वा संधारयेद् गर्भरक्षा बालरक्षा च जायते सर्वे रोगा विनश्य सर्वा प्रशाम्यति कुदुष्ठिजम् भयम् नश्येत् तथा प्रेतादिजम् भयम् मया तत्ते मृतसञ्जीवनम् परम् अल्पमृत्युहरम् स्तोत्रम् मृतवत्सत्त्वनाशनम् इति सुदर्शनसंहितोक्तम् अमृतसञ्जीवनधन्वन्तरीस्तोत्रम्